गणानाम् त्वा गणपतिगम् हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् ॐ महागणपतये नमः। अथ महन्यासम् अथातः पञ्चाङ्गरुद्राणाम् व्यासपूर्वकम् जपहोमार्चनाभिषेकविधिम् व्याख्यास्यामः। या ते रुद्रशिवा तनूरघोरा पापकाशिनी त्वजानस्तनुवासन्तमया गिरिसन्ताभिजागसीः शिखायै नमः। अस्मिन्महत्यर्णवेऽन्तरिक्षे भवा अधि तेषागुम् सहस्रयोजने वधन्वालितन्वसि शिरसे नमः। सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषागुम् सहस्रयोजने वधन्वालितन्वसि ललाटाय नमः। हगुंसुचिषद्वसुरन्तरिक्षसद्धोता वेदिषदतिथिनुरोढसत् नृषद्वरसदृतसद्यो वसदब्जा गोजारितज अद्रिजारितम् बृहत् भ्रुवोर्मध्याय नमः। त्र्यम्बकैकजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीजमामृतात् नेत्राभ्याम् नमः। नमः श्रुत्याय च पच्याय च नमः काट्याय च दीप्याय च नमः सूर्याय च सरस्याय च नमो नाव्याय च वैशन्ताय च कर्णाभ्याम् नमः। मानस्तोकेतनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभावितो वधीर्घविष्मन्तो नमसा विधेमते नासिकायै नमः। अवतत्यधनस्त्वगुम् सहस्राक्षसतेषुधे निशीर्यशल्यानाम् मुखा शिवो नः सुमना भव मुखाय नमः। नीलग्रीवाश्रितिकण्ठाः सर्वा अधः क्षमाचराः तेषागुम् सहस्रयोजने वधन्वालितन्वसि कण्ठाय नमः। नीलग्रीवाश्रितिकण्ठादिवगुम् रुद्रा उपसृताः तेषागुम् सहस्रयोजने वधन्वालितन्वसि उपकण्ठाय नमः। नमस्ते अस्त्वायुधायानातताय धृष्टवेः उभाभ्यामुतते नमो बाहुभ्याम् तव धन्वने बाहुभ्याम् नमः। याते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्मजा परिभुज उपबाहुभ्याम् नमः। पर्यो रुद्रस्य हेतिर्वृणक्तुपरित्वेषस्य दुर्मतिरघायोः अवस्थिरा मघवद्भस्तनुष्वमेढ्भस्तोकागतनजाय मृणज मणिबन्धाभ्याम् नमः। ये तीर्थानि प्रचरन्ति शृगावन्तो नृषङ्गिणः तेषागुम् सहस्रयोजने वधन्वालितन्वसि हस्ताभ्याम् नमः। सद्यो जातम् प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनातिभवे भवस्व माम् भवोद्भवाय नमः। अङ्गुष्ठाभ्याम् नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। तर्जनीभ्याम् नमः। अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। मध्यमाभ्याम् नमः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्।
अनामिकाभ्याम् नमः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो कनिष्ठिकाभ्याम् नमः नमो वह्किरिकेभ्यो देवानागम् हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः पृष्ठाय नमः नमस्तक्षभ्यो रसकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः कक्षाभ्याम् नमः नमो हिरण्यबाहवेशेनान्ये दिशाञ्चपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमः पार्श्वाभ्याम् नमः विद्यन्धनः कपर्दिनो विशल्यो बाणवागुम्भुत अनेशन्नस्येषव आहुरस्य निषङ्गतिः जठराय नमः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीम् ज्यामुते माम् कस्मै देवाय कविषा विधेम नाभ्यै नमः मेढुष्टमशिवतम शिवो नः सुमना भव परवे मृगुष आयुधम् निधाय कृत्तिम् वसान आचर पिनाकम् बिभ्रदागहि कट्यै नमः ये भूतानामधिपतयो विशिखासः कपर्दिनः तेषागम् सहस्रयो जने वधन्वानि तन्वसि गुह्याय नमः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् तेषागम् सहस्रजो जने वधन्वानि तन्मसि अण्डाभ्याम् नमः सशिरा जातवेदा अक्षरम् परमम् पदम् वेदानागम् शिरसि माता आयुष्मन्तम् करोतु माम् अपानाय नमः मानो महान्तमुतमानो अर्भकम् मानवुक्षन्तमुतमानवुक्षितम् मानो वधेः पितरम् मोतमातरम् प्रजामानस्तनुवो रुद्ररीरिषः ऊरुभ्याम् नमः एष ते रुद्रभागस्तञ्जुषस्वतेनावसेन परो मोजवदोतीह्यवतदधन्वा पिनाकहस्तकृत्तिवासाः जानुभ्याम् नमः स्वगम् सृष्टचित्समपाबाहुसर्जोऽध्वधन्वा कृतिहिताभिरस्ता बृहस्पते परिधीया रथेन रक्षोहामित्रागम् अबबाधमानः जङ्घाभ्याम् नमः विश्वम् भूतम् भुवनम् चित्रम् बहुधा जातम् जायमानम् च यत् सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु गुल्फाभ्याम् नमः ये पथाम् पथिरक्षय ऐलभृदायम् युधः तेषागम् सहस्रयो जने वधन्वानि तन्मसि पादाभ्याम् नमः अध्यवोचदधिभक्ता प्रथमो दैव्योऽभिषक् अहीगिश्च सर्वान् जम्भजन् सर्वाश्च जादुधान्यः कवचाय नमः नमो बिल्बिले च कवचिने च नमः श्रुताय च श्रुतसेनाय च उपकवचाय नमः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो गन्तेभ्यो करन्नमः नेत्रत्रयाय नमः प्रमुञ्च धन्वनस्त्वमुभयोरात्रियोर्ध्याम् याश्च ते हस्तगिषभः पराता भगवो वप अस्त्राय नमः यजेतावन्तश्च भूजागुंसश्च दिशो रुद्रावितस्थिरे तेषागम् सहस्रयो जने बधन्वानि तन्मसि इति दिग्बन्धः ॐ मूर्ध्ने नमः नम् नासिकायै नमः मों ललाटाय नमः भं मुखाय नमः
गम् कण्ठाय नमः वम् हृदयाय नमः तेम् दक्षिणहस्ताय नमः रुम्बावहस्ताय नमः द्राम्नाभ्यै नमः यम् पादाभ्याम् नमः सद्यो जातम् प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनादिभवे भवस्व माम् भवोद्भवाय नमः पादाभ्याम् नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलः प्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः ऊर्ध्वमध्यमाभ्याम् नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः हृदयाय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् मुखाय नमः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो मूर्ध्ने नमः अस्य श्रीहंसगायत्री स्तोत्रमहामन्त्रस्य अव्यक्तपरब्रह्म ऋषिः अनुष्ठुप्छन्दः परमहंसो देवता हंसाम् बीजम् हंसीम् शक्तिः हंसूम् कीलकम् परमहंसप्रसादसिद्ध्यर्थे जपे विनियोगः हंसाम् अङ्गुष्ठाभ्याम् नमः हंसीम् तर्जनीभ्याम् नमः हंसूम् मध्यमाभ्याम् नमः हंसैम् अनामिकाभ्याम् नमः हंसौम् कनिष्ठिकाभ्याम् नमः हंसः करतलकरपृष्ठाभ्याम् नमः हंसाम् हृदयाय नमः हंसीम् शिरसे स्वाहा हंसूम् शिखायै वषटु हंसैम् कवचाय हुम् हंसौम् नेत्रत्रयाय वंषटु हंसः अस्त्राय फटु भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम् गमागमस्तम् गमनादिशून्यम् चिद्रूपदीपम् तिमिरापहारम् पश्यामि ते सर्वजनान्तरस्थम् नमामि हंसम् परमात्मरूपम् देहो देवालयप्रोक्तो जीवो देवः सनातनः त्यजेदज्ञाननिर्माल्यम् सोऽहम् भावेन पूजयेतु हंस हंसः परमहंसः सोऽहम् हंसः हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयातु हंस हंसेति यो ब्रूयाद्धंसो नाम सदाशिवः एवम् न्यासविधिम् कृत्वा ततः सम्पुटमारभेत् ॐ भूर्भुवस्सुवः ॐ लम् त्रातारमिन्द्रमवितारमिन्द्रगुम् हवे हवे सुहवगुम् सोरमिन्द्रम् हुवेनु शक्रम् पुरुहूतमिन्द्रज्ञः स्वस्ति नो भगवदात्विन्द्रः ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे इन्द्राय नमः ॐ भूर्भुवस्सुवः ॐ रम् त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो भयासि शिष्ठाः यजुष्ठो वह्नितमस्सोऽसु चालो विश्वाद्वेषागुंसि प्रमोघ्यस्मत् ॐ नमो भगवते रुद्राय ॐ नम् आग्नेयदिग्भागे अग्नये नमः ॐ भूर्भुवस्सुवः ॐ हम् सुगन्नः पन्थामभजम् कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुम् हविषा यजाम ॐ नमो भगवते रुद्राय ॐ
दक्षिणदिग्भागे यमाय नमः। ॐ भूर्भुवस्सुवः। ॐ शं असुन्वन्तमयजमानमिच्छस्तेन स्येत्याम् तस्करस्यान्वेषि अन्यमस्मदिच्छसात इत्या नमो देवि निरृते तुभ्यमस्तु। ॐ नमो भगवते रुद्राय। ॐ भं निरृतिदिग्भागे निरृतये नमः। ॐ भूर्भुवस्सु